नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। ह्यः पर्यन्तम् अस्माभिः लिट्लकारे यानि सूत्राणि अपेक्षितानि सन्ति तेषां सर्वेषां सूत्राणां व्याख्यानं दृष्टम्। अस्मिन् पाठे वयं लिट्लकारे द्विवचनादारभ्य प्रथमपुरुष द्विवचनादारभ्य उत्तमपुरुष बहुवचनपर्यन्तं रूपाणि कथं सिद्ध्यन्ति इति विषये रूपसिद्धिं कुर्मः। तत्र परोक्षे लिट् इति सूत्रेण लिट्लकारविवक्षायाम् अनुबन्धलोपे लु इति स्थिते लस्य इत्यधिकृत्य तिप्तश्जि इति परस्मैपदे पुरुषसंज्ञायां वचनसंज्ञायां च प्रथमपुरुषद्विवचनविवक्षायां तिप्तश्झिसिप्तस्थमिब्वस्मस्ता आतां झ तासातां ध्वम् इड्वहिमहिं इति सूत्रेण तस् प्रत्ययः भू तस् इति स्थिते परस्मैपदानां नलतु सुस्थलतु सणल्वमाः इति सूत्रेण अतुस् प्रत्ययः भवति। भू अतुस् अतुस् प्रत्ययः न अतुस् इति आदेशः भवति। भू अतुस् इति स्थिते इति जाते इदानीम् अयम् अतुस् अजादिप्रत्ययः अतः भुवो उग्लुङ् लिटोः भुवो उगागमः स्यात् लुङ् लिटोः अचि इति भूधातोः उगागमे कित्वात् भूधातोः अन्तावयवे भूव अतुस् इति जाते इदानीं लिटि धातोरनभ्यासस्य लिटि परे अनभ्यासधात्ववयवस्य एकाचः प्रथमस्य द्वेस्तः आदिभूतादिचः परस्य तु द्वितीयस्य इति भूवित्यस्य द्वित्वे भूव भूव अतुस् इति जाते इदानीम् अत्र पूर्वस्य भूव इत्यस्य पूर्वोऽभ्यासः अत्र यद्विहिते तयोः पूर्वः अभ्याससंज्ञः स्यात् इति अभ्याससंज्ञायां हलादिशेषः अभ्यासस्य आदिः हल् शिष्यते अन्ये हलो लुप्यन्ते इति अत्र वकारस्य लोपः भू भूव अतुस् इति जाते इदानीं ह्रस्वः अभ्यासस्य ह्रस्वः स्यात् इति ह्रस्वे भूव अतुस् इति जाते भवतेरः भवतेरभ्यास उकारस्य अहस्या लिटि इति उकारस्य अकारः भ भूव अतुस् इति जाते इदानीम् अभ्यासे चर्चा अभ्यासे झलां चरः स्युः जशश्च इति भकारस्य जष्ट्वे ब भूव अतुस् इति जाते बभूवतुस् इति भवति। इदानीं ससजुषोरुः इत्यनेन सकारस्य ऋत्वे अनुबन्धलोपे बभूवतुर् इति जाते इदानीं खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गे बभूवतुः इति रूपं सिद्ध्यति। तदनन्तरं लिट्लकारे भूधातोः प्रथमपुरुष बहुवचनविवक्षायां परोक्षे लिट् इति सूत्रेण भूलिट् इति जाते अनुबन्धलोपे तस्य बहुवचने तिप्तश्झिसिप्तस्त इत्यादि सूत्रेण झि इति प्रत्ययः भू झि इति जाते इदानीं झि इत्यस्य स्थाने परस्मैपदानां नलतु सुस्थलतु सणल्वमाः इति सूत्रेण उस् इति प्रत्ययः भू उस् इति जाते अत्र सकारस्य हलन्त्यमित्यनेन इत्संज्ञा प्राप्नोति विभक्तिश्च इति सूत्रेण उस् इत्यस्य विभक्तिसंज्ञा वर्तते विभक्तिस्थाः तवर्गसकारमकाराः इतो न स्युः इति अस्य सकारस्य इत्संज्ञा न भवति निषिध्यते अतः भू उस् इत्यवस्थायाम् अयम् उस् इति अजादिप्रत्ययः अस्ति अतः भुवो उग्लुङ् लिटोः भुवो उगागमः स्यात् लुङ् लिटो रचि इति उक् इति आगमे कित्वात् भू इत्यस्य अन्तावयवे भूव उस् इति जाते इदानीं लिटि धातोरनभ्यासस्य अनभ्यासधात्ववयवस्य एकाचः प्रथमस्य द्वेस्तः आदिभूतादिचः परस्य तु द्वितीयस्य इति द्वित्वे भूव भूव उस् इति जाते इदानीं पूर्वोऽभ्यासः इति सूत्रेण पूर्वस्य अस्य भूव इत्यस्य अभ्याससंज्ञायां हलादिशेषः अभ्यासस्य आदिः हल् शिष्यते अन्ये हलो लुप्यन्ते इति वलोपे भू भूव उस् इति जाते इदानीं ह्रस्वः अभ्यासस्य ह्रस्वः स्यात् लिटि इति अभ्यासरस्वे भूव उस् इति जाते इदानीं भवतेरः इत्यनेन
भू इति उकारस्य अकारादेशे भ भूव उस् इति जाते अभ्यासे चर्चा इत्यनेन भ इत्यस्य बकारादेशे ब भूव उस् इति जाते ससजुषोरुः इत्यनेन रु आदेशे बभूव उरु इति जाते उकारस्य उपदेशे इत्यनेन इत्संज्ञायां तस्य लोपः बभूवस् इति जाते बभूवर् बभूवुर् इति जाते इदानीं खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गे बभूवुः इति रूपं सिद्ध्यति। अग्रे भूधातोः मध्यमपुरुष एकवचनविवक्षायां लिट्लकारे परोक्षे लिट् इति सूत्रेण अनुबन्धलोपे तिप्तश्चि इत्यादि सूत्रेण सिप् प्रत्ययः भू सिप् इति जाते। इदानीं परस्मैपदानां णलोतु सुस्थलतु सवर्णल्वमाः इति सूत्रेण थल् प्रत्ययः भू थल् इति जाते। इदानीं लिट् च आर्धधातुकस्य इड्वलादेः इति सूत्रद्वयमत्र आयाति नूतनतया। तत्सूत्रविषये अस्माभिः इदानीम् अध्ययनं कर्तव्यम्। तर्हि लिट् च इति सूत्रेण किं विधीयते? लिट् च इति पदच्छेदः द्विपदं सूत्रं लिट् इति प्रथमा विभक्ति एकवचनं लिट् इति शब्दस्य च इति अव्ययम् तिंशित् सार्वधातुकम् इति सूत्रात् सार्वधातुकम् इति अनुवर्तते आर्धधातुकं शेषः इति सूत्रात् आर्धधातुकम् इति च अनुवर्तते। एवञ्च लिट् च इति सूत्रस्य अर्थः लिडादेशस्तिङ् आर्धधातुकसंज्ञः स्यात् इति। लिडादेशे लिट् स्थाने यः तिङ् सिप् आगतः अस्य आर्धधातुकसंज्ञा अनेन सूत्रेण विधीयते। सिप् स्थाने यः थल् इति आदेशः आगतः स्थानिवदादेशो अनल् विधौ इत्यनेन स्थानिनि सति यद्भवति तदादेशे भवति। स्थानिनि सिप् सिपि आर्धधातुकसंज्ञा भवति तत् इदानीं थल् इति आदेशेपि भवति। एवञ्च थल् अयम् आर्धधातुकः। आर्धधातुकसंज्ञायाम् इदानीं किं प्रयोजनं? थल् इत्यस्य लिट् लकारस्य थ इत्यस्य आर्धधातुकसंज्ञायां प्रयोजनं किं? लिट् च इति सूत्रेण आर्धधातुकसंज्ञा विहिता। प्रयोजनं किम् इति चेत् अत्र उच्यते आर्धधातुकस्य इड् वलादेः इति। आर्धधातुकस्य इट् वलादेः इति पदच्छेदः त्रिपदं सूत्रम्। आर्धधातुकस्य इति आर्धधातुक इति शब्दस्य षष्ठी विभक्ति एकवचनं इट् इति प्रथमा विभक्ति एकवचनं विधीयमानम् अनेन सूत्रेण इडागमः विधीयते। वलादेः इति षष्ठी विभक्ति एकवचनं। अत्र सूत्रे वलादेः इत्यत्र समासः वर्तते। वल् नाम प्रत्याहारः। वल् आदिः यस्य सः वलादिः तस्य वलादेः इति। आर्धधातुकस्य इति वलादेः इत्यत्र अन्वेति। आर्धधातुकस्य इति वलादेः इत्यत्र अन्वेति। एवञ्च सूत्रार्थः वलादेः आर्धधातुकस्य इडागमः स्यात्। अत्र पश्यतु थ इति लिट् च इति सूत्रेण थ इत्यस्य आर्धधातुकसंज्ञा वर्तते। अयं थकारः वलादिः वर्तते। वल् नाम वल् प्रत्याहारे वरट् ल ञमगणन झभ गडद जबगडद इति थकारः अस्ति खलु। एवञ्च वलादि आर्धधातुकः वर्तते। अतः अस्य इट् इति आगमः। इट् इत्यत्र अयम् इट् तित् अस्ति। तित् हलन्त्यमित्यनेन अस्य इत्संज्ञा तस्य लोपः। अतः इटः अनुबन्धलोपः इति उच्यते। इटः अनुबन्धलोपे। अनुबन्धलोपः इत्युक्ते हलन्त्यम् इति सूत्रेण इत्संज्ञा कृता तस्य लोपः इति सूत्रेण लोपश्च कृतः इत्यर्थः। अयम् इट् तित् टित्वात् यस्य विहितः तस्य आद्यवयवत्वेन भवति। एवञ्च अयं वलादेः आर्धधातुकस्य इडागमः विहितः। थल् वलादि आर्धधातुकः वर्तते। अतः अस्य आद्यवयवत्वेन भवति। आद्यवयवत्वेन भवति चेत् भू इ थल् इति जातम्। अयम् इट् थकार इकारः थकारस्य अवयवः। एवञ्च अयं थल् प्रत्ययः अजादिः अस्ति। अतः भुवो उग्लुङ् लिटोः भुवो उगागमः स्यात् लुङ् लिटो रचि। अजादि लिट् अस्ति। अतः उगागमे कित्वात् भूधातोः अन्तावयवत्वेन भवति। टित् अस्ति चेत् टित् यस्य विहितः तस्य आद्यवयवः। कित् अस्ति चेत् कित् यस्य विहितः तस्य अन्तावयवः भवति। अयं टित् अतः थल् थकार वलादेः आर्धधातुकस्य थलः इट् विहितः। अतः थकारस्य आद्यवयवत्वेन अयम् इकारः आगच्छति। अयं वुक् भूधातोः विहितः। अतः कित् अस्ति। अतः
भूधातोः अन्तावयवत्वेन आगच्छति। एवञ्च भूव् इ थ इति जाते लिटि धातोरनभ्यासस्य लिटि परे अनभ्यासधात्ववयवस्य एकाचः प्रथमस्य द्वे स्तः आदिभूतादचः परस्य तु द्वितीयस्य इति द्वित्वे भूव् भूव् इ थ इति जाते। इदानीं पूर्वोऽभ्यासः इत्यनेन पूर्वस्य भूव् इत्यस्य अभ्याससंज्ञायां हलादिशेषः इत्यनेन वकारस्य लोपः। अभ्यासस्य आदिः हल् शिष्यते, अन्ये हलो लुप्यन्ते। एवञ्च भूव् इ थ इति जाते ह्रस्वः। अभ्यासस्य अचो ह्रस्वः स्यात् इति ऊकारस्य ह्रस्वे उकारे भूव् इ थ इति जाते भवतेरः। अभ्यासस्य भवतेः अभ्यास उकारस्य अहस्य लिटि इति उकारस्य अकारे भूव् इ थ इति जाते। इदानीं अभ्यासे चर्चा इति सूत्रेण अभ्यासभकारस्य जष्ट्वे बकारे भूव् इ थ मेलने बभूविथा इति रूपं सिद्ध्यति। अत्र भवद्भिः इदानीम् अवगन्तव्यः विषयः वर्तते। लट् लोट् लङ् विधिलिङ् एते उभयसार्वधातुकाः लिट् आशीर्लिङ् इति एतौ उभय आर्धधातुकौ लुट् लृट् लुङ् लृङ् इति एते चत्वारः आख्यात सार्वधातुकाः विकर्ण आर्धधातुकाः इति। एतत् भवन्तः कण्ठस्थीकरणं कुर्वन्तु, अग्रे अस्य उपयोगः भवति। तदनन्तरं भूधातोः मध्यमपुरुषद्विवचनविवक्षायां भू लिट् परोक्षे लिट् इति सूत्रेण लिट् लकारे तिप्तश्च इति सूत्रेण थस् प्रत्यये भू थस् इति जाते। परस्मैपदानां णलतु सुस्थलतु सरणल्वमाः इति सूत्रेण थस् स्थाने अथुस् आदेशे भू अथुस् इति जाते। इदानीम् अथुस् इत्यत्र अजादिः अयं लिट्लकारः वर्तते इति कृत्वा भुवो उग्लुङ् लिटोः भुवो उगागमः स्यात् लुङ् लिटो रचि इति उगागमे भूव् अथुस् इति जाते। लिटि धातोरनभ्यासस्य लिटि परे अनभ्यासधात्ववयवस्य एकाचः प्रथमस्य द्वे स्तः आदिभूतादचः परस्य तु द्वितीयस्य इति भूव् इत्यस्य द्वित्वे भूव् अथुस् इति जाते। पूर्वोऽभ्यासः इत्यनेन पूर्वस्य अभ्याससंज्ञायां भूव् अथुस् इति जाते। इदानीं हलादिशेषः अभ्यासस्य आदिः हल् शिष्यते, अन्ये हलो लुप्यन्ते इति लोपे वकारस्य लोपे भूव् अथुस् इति जाते ह्रस्वः। अभ्यासस्य अचो ह्रस्वः स्यात् इति दीर्घ ऊकारस्य ह्रस्व उकारे भूव् अथुस् इति जाते भवतेरः। भवतेरभ्यास उकारस्य अहस्य लिटि इति भवतेरः इति सूत्रेण भू इति उकारस्य अकारे भूव् अथुस् इति जाते। अभ्यासे चर्चा अभ्यासे जलांचरः स्युः जशश्च इति भकारस्य बकारादेशे भूव् अथुस् इति जाते। ससजुषोरुः इत्यनेन सकारस्य ऋत्वे अनुबन्धलोपे बभूवथुर् इति जाते। खरवसानयोर्विसर्जनीयः इति सूत्रेण विसर्गे रेफस्य बभूवथुः इति रूपं सिद्ध्यति। अग्रे अस्माभिः भूधातोः मध्यमपुरुष बहुवचनं द्रष्टव्यमस्ति। तत्र परोक्षे लिट् इति सूत्रेण लिट्लकारविवक्षायाम् अनुबन्धलोपे लस्य इत्यधिकृत्य तिप्तश् इत्यादि सूत्रेण थ इति प्रत्ययः भू थ इति जाते। परस्मैपदानां णलतु सुस्थलतु सरणल्वमाः लिटस्तिबादीनां नवानां नलादयः नमस्युः इति अ इति थकारस्य स्थाने आदेशः भवति भू अ इति जाते। इदानीम् अजादि अयं प्रत्ययः इति कृत्वा भुवो उग्लुङ् लिटोः भुवो उगागमः स्यात् लुङ् लिटो रचि इति उगागमे कित्वात् भू इत्यस्य अन्तावयवे भूव् अ इति जाते। लिटि धातोरनभ्यासस्य लिटि परे अनभ्यासधात्ववयवस्य एकाचः प्रथमस्य द्वे स्तः आदिभूतादचः परस्य तु द्वितीयस्य इति द्वित्वे भूव् अ इति जाते। पूर्वोऽभ्यासः इत्यनेन पूर्वस्य भूव् इत्यस्य अभ्याससंज्ञायां हलादिशेषः अभ्यासस्य आदिः हल् शिष्यते, अन्ये हलो लुप्यन्ते इति वकारस्य लोपे भूव् अ इति जाते। ह्रस्वः अभ्यासस्य अचो ह्रस्वः स्यात्
इति ह्रस्वे भु भूव आ इति जाते भवतेरः भवतेरभ्यास उकारस्य अहस्य लिटि इति उकारस्य अकारे भ भूव आ इति जाते अभ्यासे चर्चा इति सूत्रेण भकारस्य स्थाने बकारादेशे जष्ट्वे ब भूव आ इति जाते मेलने बभूव इति रूपं सिद्ध्यति। इदानीं लिट्लकारे परोक्षे लिट् इति सूत्रेण भूधातोः लिट्लकार विवक्षायाम् उत्तमपुरुष एकवचने भू लिट् भू मिप् पु इत्यस्य हलन्त्यम् उपदेशे अजनुनासिक इत्यनेन लोपे भूमि इति जाते तिप्तश्च इति सूत्रेण मिप् प्रत्ययः तत्र मि इत्यस्य स्थाने परस्मैपदानां नलतु सुस्थलतु सरणल्वमाः इत्यनेन नल् प्रत्ययः अयं प्रत्ययः जातः। इदानीं नकारः आदौ अस्ति अतः चुटु प्रत्ययाद्यौ चुटु इतौ स्तः प्रत्ययस्य आदौ यदि टवर्गः अथवा चवर्गः अस्ति चेत् तस्य इत्संज्ञा भवति। हलन्त्यम् इति लकारस्य इत्संज्ञायां तस्य लोपः इत्यनेन लोपे नकारस्यापि लोपे आ इति अवशिष्यते। एवञ्च भू आ इति जाते अजादिप्रत्ययः अयमिति कृत्वा भुवो उग्लुङ् लिटोः इत्यनेन उगागमे भूव अ इति जाते लिटि धातोरनभ्यासस्य लिटिपरे अनभ्यासधात्ववयवस्य एकाचः प्रथमस्य द्वेस्तः आदिभूतादचः परस्य तु द्वितीयस्य इति द्वित्वे भूव भूव अ इति जाते। इदानीं पूर्वोऽभ्यासः इति सूत्रेण अभ्यासस्य भूव इत्यस्य पूर्वस्य अभ्याससंज्ञायां हलादिशेषः अभ्यासस्य आदिः हल् शिष्यते अन्ये हलो लुप्यन्ते इति वलोपे भू भूव आ इति जाते ह्रस्वः अभ्यासस्य अचोरस्व स्यात् लिटि इति ह्रस्वे भू भूव आ इति जाते भवतेरः इत्यनेन उकारस्य अकारादेशे भ भूव आ इति जाते। इदानीम् अभ्यासे चर्चा इति सूत्रेण अभ्यासे जलांचरः स्युः जशश्च इति जष्ट्वे ब भूव आ मेलने बभूव इति रूपं सिद्ध्यति। अग्रे परोक्षे लिट् इति सूत्रेण भूधातोः लिट्लकार विवक्षायां मध्यमपुरुषद्योतनविवक्षायां च तिप्तश्च इति सूत्रेण वस् प्रत्यये भू वस् इति जाते अत्रापि सकारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा प्राप्नोति। अस्य वस् इत्यस्य अभ्यास विभक्ति संज्ञा वर्तते अतः न विभक्तौ तु स्माः इत्यनेन विभक्तिस्थाः तवर्गसकारमकाराः इतो न स्युः इत्यर्थकेन न विभक्तौ तु स्माः इति सूत्रेण सकारस्य इत्संज्ञा न भवति अतः लोपः न भवति। तदनन्तरं परस्मैपदानां नलतु सुस्थलतु सरणल्वमाः इति सूत्रेण वस् इत्यस्य स्थाने व इति आदेशे भू वा इति जाते। इदानीम् अयम् आर्धधातुकः लिट् च लिडादेशस्तिङ् आर्धधातुकसंज्ञः स्यात् इति अस्य आर्धधातुकसंज्ञा। यद्यपि अत्र सर्वत्र मिप् वा भवतु नल् वा भवतु एतेषां सर्वेषामपि आर्धधातुकसंज्ञा वर्तते किन्तु आर्धधातुकसंज्ञायाम् अत्र प्रयोजनं नास्ति इति कृत्वा अत्र तत् अस्माभिः न पृष्टं वर्तते। अत्र तु वाकारस्य आर्धधातुकसंज्ञायां प्रयोजनमस्ति इति कृत्वा अत्र लिखितमस्ति लिट् च इति सूत्रेण वकारस्य आर्धधातुकसंज्ञा अस्ति। अयं वलादिः वकारः आदौ प्रत्ययस्य आदौ वकारः वर्तते आर्धधातुकः वर्तते अतः आर्धधातुकसैड्वलादेः वलादेः आर्धधातुकस्य इट् स्यात् इति इडागमे टित् टित्वात् वकारस्य आद्यवयवः भवति भू इ वा इति जातम्। इदानीम् इट् टित्वात् वकारस्य अवयवः अजादिप्रत्ययः अयं जातः। इदानीम् अतः भुवो उग्लुङ् लिटोः इति सूत्रेण भुवो उगागमः स्यात् लुङ् लिटो रचि इति उगागमे भूव इ वा इति जाते। इदानीं लिटि धातोरनभ्यासस्य इति एतत् अत्र न वक्तव्यं लिटि धातोरनभ्यासस्य इत्यनेन अभ्यासस्य द्वित्वे भूव भूव इव इति जाते पूर्वोऽभ्यासः इति सूत्रेण पूर्वस्य भूव इत्यस्य अभ्याससंज्ञायां हलादिशेषः अभ्यासस्य आदिः हल् शिष्यते अन्ये हलो लुप्यन्ते इति वलोपे भूव इव इति जाते ह्रस्वः अभ्यासस्य अचोरस्वस्य लिटि इति ऊकारस्य ह्रस्वे भूव इव इति जाते भवतेरः इति सूत्रेण उकारस्य अकारादेशे भ भूव इ व इति जाते। इदानीम् अभ्यासे चर्चा इति सूत्रेण जष्ट्वे ब भूव इव इति जाते मेलने बभूविव इति रूपं सिद्ध्यति।
इदानीं भूधातोः मध्यमपुरुषबहुवचनविवक्षायां परोक्षे लिट् इति सूत्रेण लिट् लकारे तिप्तश्च इति सूत्रेण मस् प्रत्यये भूमस् इति जाते इदानीं परस्मैपदानां णलतु सुस्थलतु सरणल्वमाः इत्यनेन मा आदेशे भूम इति जाते अयं मकारः वलादि आर्धधातुकः अस्ति इति कृत्वा लिट् च इति सूत्रेण अर्धधातुकसंज्ञायाम् अर्धधातुकसेड् वलादेः इति इडागमे टित् टित्वात् मकारस्य आद्यवयवे भू इ म इति जाते इदानीम् अयम् अजादिः सञ्जातः इति कृत्वा भुवो उग्लुङ्लिटोः इत्यनेन भूधातोः उगागमे कित्वा तन्तावयवे भूव इ म इति जाते लिटि धातुरनभ्यासस्य इत्यनेन द्वित्वे भूव भूव इ म इति जाते इदानीं पूर्वस्य भूव इत्यस्य पूर्वभ्यासः इत्यनेन अभ्याससंज्ञायां हलादिशेषः इत्यनेन वकारस्य लोपे भू भूव इव इति जाते ह्रस्वः इति सूत्रेण ह्रस्वे भू भूव इव इति जाते भवतेरः इत्यनेन उकारस्य अकारादेशे ब भूव इव इति जाते अभ्यासे चर्चा इति सूत्रेण जष्ट्वे ब भूव इ म यद्यपि अत्र म इति लेखनीयं बभूव इ म इति जाते मेलने बभूविम इति रूपं एतद् द्रष्टव्यं भू भू इम इति जाते ह्रस्वः इति ह्रस्वे बो भूव इम इति जाते भवतेरः इत्यनेन अत्वे ब भूव इम इति जाते अभ्यासे चर्चा इत्यनेन जष्ट्वे ब भूव इम मेलने बभूविम इति रूपं सिद्ध्यति नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्